ओम मुनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र सर्वादौ तावत् अस्माभिः कर्तुरीप्सिततमं कर्म इति सूत्रस्य तत्र उदाहरणानि दृष्टानि। तत्र नाम देवदत्तः तण्डुलान् पचति इत्यादिषु देवदत्तः कर्ता भवति, तण्डुलाः कर्मरूपाः भवन्ति, पचति इति तत्र क्रियापदं भवति। कर्तुः क्रियया आप्तुम् इष्टतमं कारकं यद्भवति तत् कर्मसंज्ञं भवति इति सूत्रस्य अर्थः दृष्टः। ततश्च तत्र कर्तुः किं माशेषु अश्वं बध्नाति इति तत्र प्रत्युदाहरणं दृष्टम्। अस्मिन् प्रत्युदाहरणे माषाः ये सन्ति ते माषाः कर्मणः ईप्सिताः वर्तन्ते, न तु कर्तुः। कर्तुः ईप्सिताः ईप्सिततमाः वा न सन्ति माषाः इति कृत्वा माषाणां तत्र कर्मत्वं न भवति, अधिकरणत्वमेव माषाणां भवति। ततश्च तत्र माषशब्दात् सप्तमी भवति, अश्वशब्दात् द्वितीया विभक्तिः भवति। तत्र तमग्रहणं कुतः कृतं वर्तते इति एतस्य प्रयोजनं कथयता ग्रन्थकारेण उक्तं यत् पयसा ओदनं भुङ्क्ते इति। तत्र पयसा ओदनस्य भक्षणं करोति। अत्र ओदनः तत्र ईप्सिततमः वर्तते, न तु पयः इति कृत्वा ओदनस्य एव कर्मत्वं भवति, पयसः कर्मत्वं न भवति। एवं खलु। तमग्रहणं यदि न कृतं वर्तते तर्हि यद् ईषद् ईप्सितं वर्तते, अधिकम् ईप्सितं न वर्तते पयः इति, तस्यापि कर्मत्वं स्यात्। तत्र व्याख्याभेदः अस्माभिः व्याख्यायां दृष्टः। तत्र तु तमग्रहणस्य अन्यत्र एव प्रयोजनम् अग्नेर्माणवकं वारयति इत्यादिषु माणवकस्यापि अपादानत्वं यथा न स्यात् तदर्थं तमपग्रहणं क्रियते इति किञ्चित् अत्र दिङ्निर्देशः कृतः। विस्तरेण च तत्र वारणार्थानाम् ईप्सितः इति सूत्रपठनवेलायामपि चर्चा करिष्यते। ततः पुनः तत्र विशिष्टा काचित् चर्चा कृता यत् कर्म इत्यनुवृत्तौ पुनः कर्मग्रहणम् आधारनिवृत्त्यर्थं भवति इति। आधारस्य निवृत्तिः यथा स्यात् तदर्थम् अत्र कर्मग्रहणं कृतं वर्तते इति। नाम तत्र अधिशींस्थासां कर्म इत्यत्र आधारोऽधिकरणम् इत्यतः आधारः इत्यनुवर्तते, तस्य अत्र सम्बन्धः न स्यात्। अत्र पुनः कर्मग्रहणे कृते तु आधारानुवर्तनम् इह वार्यते। नाम अधिशींस्थासां कर्म इत्यत्र यत् कर्मग्रहणं कृतं वर्तते, नाम तत्र आधारस्य कर्मत्वं भवतु तावदेव। अत्र तु पृथक्तया कर्म कृतं, नाम क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं भवति, आधारादिकस्य कर्मत्वं न भवतु, एतदर्थं पृथक्तया अत्र कर्मग्रहणं कृतं वर्तते इति प्रतिपाद्यते। अन्यथा गेहं प्रविशति इत्यत्र एव आधारभूतस्य गेहस्य कर्मत्वं स्यात्, करणत्वं तु नैव, कर्मत्वं तु नाम यत्र आधारः नास्ति तस्य कर्मत्वं न स्यात्। देवदत्तः तण्डुलान् पचति हरिं भजति इत्यादिषु तण्डुलस्य हरेः च।
इति तत्र कर्मग्रहणस्यापि अत्र अस्माभिः प्रयोजनं दृष्टं। तदनन्तरम् अधिकारः तत्र आरब्धः अभिहिते इति। तत्र अभिहिते अर्थात् अनुक्ते, अभिहितः नाम उक्तः। तत्रापि उक्तत्वम् अनुक्तत्वं कथं सरलरीत्या ज्ञातुं शक्यते इत्येतस्मिन् विषये अपि अस्माभिः तत्र काचित् चर्चा अपि कृता। विशेषेण तत्र अस्माभिः दृष्टं यत् विचारितं यत् लकाराः सकर्मकेभ्यः कर्तरिकर्मणि विधीयन्ते, अकर्मकेभ्यः भावे कर्तरि च। तत्र लकारः यदि कर्तरिविहितः वर्तते तदा आख्यातेन अर्थात् तिङा अथवा लटा, लटस्थाने तिङ् भवति, तिङ् आख्यातः इत्युच्यते। कर्ता उक्तः भवति, कर्म अनुक्तं भवति। यत्र कर्मणि अर्थे लकारः विहितः भवति तत्र कर्म अनुक्तं भवति, कर्म उक्तं भवति, कर्ता अनुक्तः भवति। अभिहितः नाम उक्तः, अनभिहितः अर्थात् अनुक्तः। अतः तादृशे उक्ते अनुक्ते वा एव तत्र नाम कर्मत्वं तत्र विभक्तिविधानं कर्तव्यं भवति। यतोहि अस्मिन् विभक्तिविधायके समग्रेपि पादे अनभिहिते इत्यस्य सम्बन्धः भवति, अधिकारो भवति। अग्रे अग्रे कारकविभक्तयः प्रायशः याः अपि अस्माभिः विधेयाः वर्तन्ते ताः अनुक्ते एव विधास्यन्ते प्रायशः। समीचीनम् इति सरलः कश्चन प्रकारः तत्र उक्तः। यद्यपि अस्मिन् विषये विस्तरेण अत्र चर्चा मूले अपि करिष्यते, नाम अभिधानं कैः कैः भवति इति अस्मिन् विषये चर्चा करिष्यते, किञ्च मूले अपि व्याख्यायामपि चर्चाः करिष्यन्ते। एवञ्च कर्मणि द्वितीया इति सूत्रं, तस्य च अर्थः अनुक्ते कर्मणि द्वितीया स्यात् इति अर्थः दृष्टः। ततः हरिं भजति इति उदाहरणम् अस्माभिः साधितं। तत्र देवदत्तादिकर्तुः अध्याहारेण अस्माभिः उदाहरणमिदम् अवगतम्। ततः तत्र अग्रे पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र कर्मग्रहणमाधारेति अधिशीङ् इत्यत्र हि आधारे इत्यनुवर्तते, इहापि तदनुवृत्तिर्मा भूदिति कर्मग्रहणम् इत्यर्थः। ननु हरिं भजति इत्यादौ असम्भवादेव तदनुवृत्तिर्न भविष्यति इत्यतः आह। अन्यथा गेहं प्रविशति इत्यत्रैव स्यात्, हरिं भजति इत्यादौ न स्यात् इति एवकारार्थः। अनभिहिते इत्यधिकृत्येति द्वितीयादिवक्ष्यते इत्यर्थः। कर्मणि द्वितीया अनभिहिते इत्यनुवृत्तं व्याचष्टे अनुक्त इति हरिं भजति इति एतावती व्याख्या अपि अस्माभिः पठिता। इतः अग्रे व्याख्या अपि द्रष्टव्या वर्तते। इति एतावान् विशेषः गते पाठे पठितः। अयञ्च चतुर्थः पाठः अस्य प्रकरणस्य सम्पन्नः। अधुना तावत् पञ्चमः पाठः अस्य प्रकरणस्य कारकप्रकरणस्यास्य आरब्धो भवति। पञ्चमे अस्मिन् पाठे सर्वादौ तत्र अग्रे व्याख्याता यत् कथयन्नस्ति तत् द्रष्टव्यम्। तुष्ट्यनुकूलपरिचरणात्मकव्यापारो भजेरर्थः। एवं खलु तत्र परिचरणः नाम, परिचरणशब्दस्य नाम तत्र सेवा इति अर्थः वक्तुं शक्यते। एवं खलु तत्र परिचर्या इत्यपि
तस्य कृते शब्दस्य व्यवहारः कर्तुं शक्यः। एवं खलु वरिवस्य शुश्रूषा, उपासनं, सेवा, उपासना इति एते अर्थाः परिचरण इति शब्दस्य भवन्ति अथवा परिचर्या इत्यस्य शब्दस्य भवन्ति। अतः किं कथयति पश्यन्तु, तुष्ट्यनुकूलपरिचरणव्यापारः। तुष्टिजनकः, अनुकूलशब्दस्य कः अर्थः स्वीक्रियते अत्र? जनकः। तुष्टिजनकः परिचरणात्मकव्यापारः नाम उपासनात्मकः व्यापारः। भजेरर्थः नाम भज इति धातोः अर्थो भवति। ततः पूजादिव्यापारेण हरिं तोषयति इत्यर्थः इति अस्य अर्थो भवति। एवं खलु इति अस्ति। अग्रे कथयति, कर्तृनिष्ठपूजनादिव्यापारप्रयोज्यतुष्टिरूपफलाश्रयत्वात् हरिः कर्म इति भवति। अत्र हरिः कर्म भवति। कर्तृनिष्ठपूजादिव्यापार नाम कर्तरि वर्तते पूजनरूपिणी या क्रिया, व्यापारः नाम क्रिया, तत्प्रयोज्यतुष्टिरूपफलाश्रयत्वं नाम तत्प्रयोज्यं तुष्टिरूपफलं यद्वर्तते, तुष्टिरूपफलाश्रयत्वं फलं यद्वर्तते तस्य आश्रयः यः वर्तते कः? हरिः। यतोहि फलाश्रयः कर्म भवति इत्युक्तं खलु, व्यापाराश्रयः कर्ता भवति। कथयति फलाश्रयत्वात् हरिः कर्म। कथयति हरिनिष्ठतुष्ट्यनुकूल हरिनिष्ठतुष्ट्यनुकूलः एकदेवदत्तनिष्ठो वर्तमानव्यापारः इति बोधः इति। आहत्य कः बोधः अत्र भवति? दार्शनिक नाम आर्थिकदृष्ट्या अथवा तत्र न्यायशैल्या कथयन् अस्ति। वाक्यस्य बोधः कः जायते? हरिनिष्ठतुष्ट्यनुकूलः एकदेवदत्तनिष्ठः नाम तत्र हरिनिष्ठतुष्ट्यनुकूलः नाम हरौ तुष्टिः भवति खलु, तत्तुष्टिजनकः, अनुकूलः नाम जनकः, एकदेवदत्तनिष्ठः नाम एकदेवदत्ते निष्ठा इति यद्भवति तत्र तथा तस्मिन् इति अर्थः अवगन्तव्यः। एकदेवदत्ते नाम एकः सः देवदत्तः वर्तते, तत् सुप्रत्ययेन एकत्वार्थः बुध्यते। वर्तमानो व्यापारः इति बोध्यः। एवं नाम तुष्ट्यनुकूलः वर्तमानः व्यापारः अत्र वर्तते। कथयति भावप्रधानमाख्यातमिति निरुक्तकारकस्य इति निरुक्तकारस्य नैव इति निरुक्तकारयास्कवचनात् इत्युक्तमस्ति। एवं खलु निघण्टुग्रन्थस्य रचयिता अपि यास्कः, तस्य व्याख्याता अपि तत्र स्वयं यास्कः एव। व्याख्यायाः नाम निरुक्तम् इति भवति। भावप्रधानमाख्यातम्, आख्यातं यद् भवति तद् भावप्रधानं भवति। एवं खलु भावः नाम क्रिया, व्यापारः, व्यापारप्रधानम् आख्यातं भवति इति भावः। क्रियाप्रधानम् अपि च अस्माकं वैयाकरणानां मते शाब्दबोधे तत्र व्यापारः मुख्यः भवति। व्यापारमुख्यविशेष्यकः शाब्दबोधः वैयाकरणानां मते भवति इति वैशिष्ट्यं किञ्चन भवति। नैयायिकानां तु तावत् शाब्दबोधे प्रथमान्तस्य मुख्यता भवति, प्रथमान्तं यद् भवति। अस्मिन् विषये तत्र इतोपि विस्तरेण चर्चा भूषणसारादिषु ग्रन्थेषु क्रियते इत्यस्ति। अस्तु, क्रियाप्रधानं तिङन्तमिति तदर्थः तदेव कथयन् अस्ति।
क्रियाप्रधानं तिङन्तम् आख्यातशब्दस्य कः अर्थः भवति तिङन्त् तिप् तिप् तस्झि इत्यादि नाम आख्यात् इति नाम भवति अतः आख्यातेन अत्र तिङन्तं स्वीक्रियते तिङन्तं क्रियाप्रधानं भवति अतः एव बोधः अत्र कस्य जायते व्यापारविशेषस्य बोधः जायते इति भावः कथ्यते एवञ्च हरिनिष्ठः नाम आहत्य अत्र बोधः तु स एव भवति यः उपरि उक्तः कः हरिनिष्ठतुष्ट्यनुकूलः एकदेवदत्तनिष्ठः वर्तमानः व्यापारः इति बोधः भवति अग्रे कथयति एवञ्च हरिनिष्ठः तुष्ट्यनुकूलव्यापाराश्रयः देवदत्तः इति प्रथमान्तविशेष्य बोधकः तार्किकसम्मतो नादर्तव्यः इति मञ्जूषादौ प्रपञ्चितं नैयायिकाः एवं वदन्ति खलु तद् अस्य चर्चा मया किञ्चित् आरब्धा आसीत् परन्तु व्याख्यात्रापि उच्यमानम् अस्ति प्रथमान्तमुख्यविशेषकः शाब्दबोधः भवति नैयायिकानां सः अत्र प्रकारेण उक्तः एव वर्तते पश्यन्तु एवं हरिनिष्ठः तुष्ट्यनुकूलव्यापाराश्रयो देवदत्तः इति प्रथमान्तविशेष्यकबोधः यः जायमानः वर्तते नाम देवदत्तस्य बोधः नैयायिकानां मते अत्र जायते तादृशः बोधस्तु नादर्तव्यः परन्तु पूर्वम् अस्माभिः किमुक्तं तदेव अस्माकं तु निरुक्तकारानुरूपं तत्र आख्यातस्वरूपं शाब्दबोधे व्यापारस्य विशेषत्वं भवति व्यापारस्य मुख्यता भवति इति भावः तदेव उक्तम् उपरि हरिनिष्ठतुष्ट्यनुकूलः एकदेवदत्तनिष्ठः वर्तमानः व्यापारः इति बोधः भवति परन्तु अत्र तु देवदत्तस्य बोधः नाम प्रथमान्तं यत् पदं तस्य बोधः नैयायिकादीनां मते भवति इति नास्ति एवं खलु आहत्य प्रथमान्तमुख्यविशेष्यकः शाब्दबोधः नैयायिकानाम् अस्ति नैयायिकानां यद् वर्तते तद् यास्कमुनिविरुद्धं वर्तते यतो हि यास्केन साक्षात् उक्तं वर्तते तत्र भावप्रधानम् आख्यातम् इति एवं खलु अतः भावः क्रिया नाम व्यापारः अतः व्यापारमुख्यविशेष्यकः शाब्दबोधः एव अस्माभिः तत्र आदर्तव्यः इति मञ्जूषादौ तत्र प्रपञ्चितं वर्तते इति कथयति एषः अग्रे उच्यते अनभिहिते द्विती अभिहिते द्विती एतावता शाब्दबोधे काचित् चर्चा विहिता यद्यपि सा चर्चा प्रकृते नास्ति प्रकृते क्व नास्ति नाम मूले प्रकृते नास्ति तथापि विषयाणाम् इतोपि स्पष्टतया उपस्थापनम् अथवा बोधनं कारयन्नस्ति एषः व्याख्याता समीचीनम् अस्तु अग्रे पश्यामः अग्रे वर्तते अभिहिते द्विति इति अस्ति खलु अयं विचारः आरब्धः एव मूले आदौ पङ्क्तिं पठामः अभिहिते तु कर्मणि प्रातिपदिकार्थमात्रेति प्रथमैव व्याख्याता कथयति हरिः सेव्यते इत्यादौ इति शेषः अभिहिते इत्यस्य अयमर्थः अत्र अवगन्तव्यः वा न वा हरिः सेव्यते तदनन्तरं प्रथमैवेति एवं किल नाम अत्र प्रातिपदिकार्थमात्र प्रथमा एव वक्तव्या यतो हि प्रातिपदिकार्थत्वं तत्र वर्तते कथयति तद्विधानं किं तद्विधौ अभिहिताधिकाभावात् क्षन्तव्यः तद्विधौ अनभिहिताधिकाराभावात् अभिहिते प्रथमा इति वार्तिकाच्च इति भावः इत्यपि अस्ति भोः
नाम प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यतः पूर्वमेव अनभिहितेति अधिकारो भवति, ततः अग्रे सः अधिकारः न भवति इति तदेव कथयन्नस्ति। तद्विधौ नाम प्रथमाविधाने अनभिहिते इति अधिकाराभावात्, नाम अस्य अधिकारः न भवति, तद्विधावनभिहिताधिकाराभावात्। अभिहिते प्रथमा इति वार्तिकात् चेति भावः, नाम एतेन नाम इति वार्तिकमपि तत्र कृतं वर्तते, नाम अभिहिते तु प्रथमाविभक्तिरेव भवति इति भावः। वा न वा? प्रातिपदिकार्थः तत्र भवत्येव इति कृत्वा, तर्हि कर्मणि प्रातिपदिकार्थत्वात् प्रथमा कुतः न इति चेत् तत्पूर्वमुक्तं खलु। मात्रग्रहणसामर्थ्यात् कारकाधिक्ये सति प्रथमा न भवति, कारकाधिक्ये सति तत्तत्कारके सति या या विभक्तिः विशेषविधानेन विहिता भवति सा सा विभक्तिः विशेषविधानसामर्थ्येन तत्र उपलब्धा भवति इति भावः। एवं खलु। अग्रे कथयति, अत्र भाष्ये कटं करोति भीष्मम् उदारं दर्शनीयं शोभनम् इत्यत्र कटशब्दात् उत्पाद्यमानया द्वितीयया, नाम किञ्चन वाक्यं वर्तते, किं कटं करोति भीष्मम् उदारं दर्शनीयम्, अत्र भीष्मम् उदारं दर्शनीयं शोभनम् इत्यादीनि सर्वाणि अपि विशेषणानि कस्य वर्तन्ते, कटम् इति द्वितीयान्तस्य वर्तन्ते। सम्यक् खलु। तर्हि कथयति, इत्यत्र कटशब्दात् उत्पाद्यमानया द्वितीयया, नाम कटशब्दादपि या द्वितीया विभक्तिः अत्र उत्पाद्यते, कर्मणः अभिहितत्वात्, नाम यत् कर्म वर्तते तस्य अभिहितत्वं वर्तते। एवं खलु। कटं करोति इति अस्ति, नाम अत्र कर्ता अपि यदि अध्याहृतः देवदत्तः कटं करोति इति, कटशब्दात् उत्पाद्यमानया द्वितीयया कर्मणः अभिहितत्वं, नाम कर्म अत्र अभिहितत्वं भजते। कथं भजते तत्तु द्रष्टव्यम्। भीष्मादयः द्वितीया न प्राप्नोति, द्वितीयाम् इत्यत्र विसर्गः स्थापनीयः स्यात्। द्वितीयां न प्राप्नोति इति आशङ्क्य तत्र तिङ् कृत्तद्धितसमासैः अभिधानम् इति परिगणितं। परन्तु अत्र विमर्शः एषः अस्ति यत् कटं करोति भीष्मम् उदारं दर्शनीयं शोभनम् इत्यत्र कटशब्दात् व्युत्पाद्यमानतया द्वितीयया, नाम या अत्र कटशब्दात् अत्र व्युत्पादनीया वर्तते या द्वितीया, यतोहि कटम् इत्यत्र द्वितीया खलु श्रूयते। कर्मणः अभिहितत्वात्, परन्तु कर्मणः अभिहितत्वम् अत्र कथमुच्यते, हरिं भजति इत्यादिषु यथा तद्वत् कटं करोति, देवदत्तः कटं करोति इति वाक्यं यदि उक्तं तर्हि अपि कटम् इत्येतस्य कर्मत्वम् अस्ति एव खलु, उक्तत्वात् अनुक्तत्वे अपि अत्र कर्मत्वम् अस्ति एव खलु। अस्तु, पश्यामः किं कथयति। कर्मणः अभिहितत्वात् भीष्मादयः द्वितीयान् न प्राप्नोति इति आशङ्क्य, द्वितीयान् न प्राप्नुवन्ति, नैव द्वितीया न प्राप्नोति, सम्यक् भीष्मादिभ्यः द्वितीया न प्राप्नोति इत्याशङ्क्य तिङ्क्षितकृतसमास तिङ्कृत्तद्धितसमासैरभिधानम् इति परिगणनम्। इत्यस्ति तत्र अभिधानं च प्रायेण तिङ्कृत्तद्धितसमासैः इत्यत्र परिगणनम् उपरि करिष्यते। परन्तु अयं यः विषयः अत्र उच्यमानः अस्ति, अत्र भाष्ये कटं करोति, एतस्य विषयस्य एकवारं स्वारस्यम् अस्ति ज्ञातव्यम्। अतः एकवारं पुनः पङ्क्तिं पठित्वा पुनः अत्र चर्चां कुर्मः। वस्तुतः अत्र यः भाष्यस्थः विचारः उपस्थाप्यमानः वर्तते खलु, तस्य सम्बन्धः नाम
यत्र अभिहितत्वं भवति तत्र कर्मणः अभिहितत्वं भवति तत्र अभिहिते कर्मणि तु प्रातिपदिकार्थमात्रे इत्यनेन प्रथमा विभक्तिः एव भवति इति उच्यते, एवं खलु। परन्तु भाष्ये कटं करोति भीष्मम् उदारं दर्शनीयं शोभनं, नाम कटम् इत्येतस्य तत्र इमानि विशेषणपदानि वर्तन्ते। उदारं भीष्मम् उदारं दर्शनीयं शोभनं, नाम भीष्मं कटं करोति, कर्ता तु अध्याहार्यः, भीष्मम् उदारं करोति, भीष्मं क्षन्तव्यः, कटं भीष्मं करोति, कटं उदारं कटं करोति, दर्शनीयं कटं करोति, शोभनं कटं करोति इत्यादिवत्। कटशब्दात् उत्पाद्यमानया द्वितीयया, नाम कटशब्दात् या द्वितीया विभक्तिः उत्पाद्यते तया कर्मणः अभिहितत्वात्, तया द्वितीयया कर्मणः एव नाम तया द्वितीयया एव कर्मणः अभिहितत्वं भवति। भीष्मादिभ्यः द्वितीया न प्राप्नोति, एवं खलु। नाम विशेषणभूताः ये सन्ति भीष्मादयः, तेभ्यः द्वितीयायाः प्राप्तिः न भवति। कुतः? यतोहि द्वितीयया तत्र आदौ तत्र द्वितीया कस्मात् विधीयते? कट इति शब्दात् विधीयते। कट तत्र कर्मरूपः, सः अभिहितः भवति, उक्तः भवति, न प्राप्नोति इत्याशङ्क्य, नाम इति शङ्काम्, इति पूर्वपक्षं तत्र उपस्थाप्य तत्र उच्यते, तत्र परिगणनं कृतम् इत्याशङ्क्य तिङ्कृतद्धितसमासैः अभिधानम् इति परिगणितं। नाम तत्र येन केनापि उक्तत्वम् इति न, अभिहितत्वं यद् वर्तते तद् येन केनापि भवतु इति नास्ति। अभिहितत्वं तु तत्र तिङ्कृतद्धितसमासैः एव भवतु इति भावः। तिङा वा, नाम तदेव तिङन्तपदेन वा, अथवा तत्र तिङन्तपदेन इति न, तिङा इत्येव, तिङा वा कृत प्रत्ययेन वा तद्धितप्रत्ययेन वा समासेन वा अभिधानं तत्र परिगणनं, विशेषेण तत्र परिगणनं कृतं वर्तते। तत्र द्वितीया या विभक्तिः भवति तया द्वितीयया एव कर्मणः उक्तत्वात्, यत् कर्मार्थे द्वितीया खलु विधीयते, कर्मणि द्वितीया इति खलु उच्यते, तर्हि द्वितीयया कर्म तत्र उक्तत्वं भजते, कर्म तत्र उक्तत्वं भवति इति कृत्वा उक्तत्वात् तत्र द्वितीया न स्यात्, प्रथमा एव स्यात्। अपि च तस्य कटस्य विशेषणानि यानि वर्तन्ते, भीष्मम् उदारं दर्शनीयं, तत्रापि प्रथमा एव स्यात्, द्वितीया न स्यात्। अत्र विस्तरेण ज्ञानाय तु भाष्यमेव द्रष्टव्यं, परन्तु नाम तदेव अभिहितत्वं, नाम येन केनापि अभिहितत्वम् इति न। द्वितीया तृतीया चतुर्थी इत्यादयः याः विभक्तयः वर्तन्ते ताभिः अभिहितत्वम् इति न। अभिहितत्वं तु तत्र तिङ्प्रत्ययेन कृतप्रत्ययेन तद्धितप्रत्ययेन समासद्वारा वा अवगन्तव्यम् इति विशेषेण भाष्ये तत्र परिगणनं कृतं वर्तते। तदेव अत एव तत्र किमुक्तं नाम प्रकृते तु क्व हरिः सेव्यते इति अग्रे वक्ष्यते, उदाहरणमग्रे वक्ष्यते, अथवा देवदत्तेन ग्रामः गम्यते इति उदाहरणान्तरमपि वक्तुं शक्यते। अत्र तु ग्रामस्य तत्र अनभिहितत्वं न भवति, अभिहितत्वं भवति, यतोहि कर्मार्थे तत्र लकारः विहितः भवति, अतः एव तत्र द्वितीया न भवति, अपि तु प्रथमा एव भवति। प्रातिपदिकार्थमात्रे प्रथमा इत्यनेनैव तत्र प्रथमा उच्यते। हरिः सेव्यते इत्यादिषु अपि तथैव प्रथमा एव उच्यते इति भावः। तद् मूले अचिरेण उच्यमानं वर्तते तद्विषये अपि। अतः तत्र कथयति किं तत्र प्रायेण इति अध्याहृत्य इत्यस्ति खलु। अभिधानञ्च इति मूले उक्तवान् खलु, अभिधानञ्च प्रायेण तिङ्कृतद्धितसमासैः इति। तिङ्कृतद्धितसमासैः नाम भाष्ये यद् उक्तं वर्तते, नाम अभिधानं
कैः कैः अवगन्तव्यं तत्र प्राय इति वचनस्य अध्याहारः क्रियते। प्रायेण इति कुतः उच्यते इति अग्रे वक्ष्यते। नाम प्रायशः एतैः चतुर्भिरेव अभिधानम् उक्तत्वं वा अनुक्तत्वं वा परिशीलनीयं भवति, परन्तु क्वचित् एतदतिरिच्यापि उक्तत्वं वा अनुक्तत्वं वा द्रष्टव्यं भवति। तद् मूले अग्रे स्पष्टीभविष्यति। अत्र महती चर्चा वर्तते। प्रायेण इति कुतः उक्तं, प्रायेण इति उक्त्वा किम् अन्येनापि केनचन अभिधानत्वं भवति वा इति अस्मिन् विषये चर्चा मूले एव अग्रे करिष्यते। सद्यः तु बुद्धौ भवतु तिङा कृतप्रत्ययेन तद्धितेन तद्धितप्रत्ययेन समासेन च तत्र अभिहितत्वम् अनभिहितत्वं वा अस्माभिः अवगन्तव्यं भवति। एवं खलु। किं कथयति व्याख्याता समासैः इत्यनन्तरं विवक्षितमिति शेषः। नाम अस्मिन् तत्र वाक्यस्य सम्पूर्त्यर्थम् इदं पदमपि पङ्क्तौ योजनीयं। विवक्षितं नाम अभिधानम् एतैः विवक्षितम् अस्ति इति। समीचीनम्। अतः एव तत्र इदमुक्तम्। उदाहरति इदानीं क्रमशः एकैकस्य उदाहरणमपि अत्र प्रस्तौष्यति एवं प्रस्तौष्यति, उपस्थापयिष्यति। तिङ् इति मूले उक्तं खलु, तिङ् तदनन्तरम् अर्थविरामः दृश्यते, तिङ् अर्थविरामः हरिसेव्यते इत्येवं दृश्यते खलु। कथयति तिङ् इति कथयति अविभक्तिकनिर्देशोऽयं तिङाभिधानप्रदर्शनाय इति। नाम अविभक्तिकः निर्देशः कृतः वर्तते। तिङ् इदं पदं नास्ति, यद्यपि तिङ् इति शब्दस्य प्रथमाविभक्तेः एकवचने अपि तिङ् एव भवति, तिङ् इत्येव भवति वा न वा, परन्तु प्रकृते तत्र तिङन्तेन नाम तिङ् इति यद् उक्तं वर्तते मूले तत्र विभक्तेः अभिधानं नास्ति इति एषः कथयति। कुतः? यतः अग्रे कृत्, तद्धित, समास इति एते सर्वेपि अविभक्तितया निर्दिष्टाः वर्तन्ते। अस्य अविभक्तितया निर्देशः क्वचिद् विषयस्य कथनाय आश्रीयते शास्त्रेषु, प्राक्तनग्रन्थेषु अपि दृश्यते। तस्यैव अनुकरणं कृत्वा एतेन अत्र तिङ् इति उक्तं वर्तते। अस्तु, इति अविभक्तिकनिर्देशोऽयं तिङ् अभिधानप्रदर्शनः। नाम तिङ् अभिधानं कस्मिन् वाक्ये भवति, किं तत्र उदाहरणं भवति, तस्य उदाहरणस्य प्रदर्शनाय भवति इति भावः। समीचीनं। तत्र उच्यते हरिः सेव्यते इति। एवं खलु। तत्र कर्ता अध्याहृतः वर्तते। लक्ष्म्या हरिः सेव्यते न इति अग्रिमे उदाहरणे अस्ति, परन्तु अत्रापि कर्ता अध्याहर्तुं शक्यः, अथवा देवदत्तेन अथवा भक्तेन इति वा वक्तुं शक्नुमः। भक्तेन हरिः सेव्यते इति वा वक्तुं तत्र शक्यते। तदेव कथयति अग्रे लःकर्मणि इति कर्मणि लकारः, लःकर्मणि च वहावे च क्रमकेभ्यः इति कर्मणि लकारः अत्र वर्तते। अतः कर्म उक्तः वर्तते केन? तिङन्तेन। तिङा नाम लकारेण, लकारस्य स्थाने तिङादेशः भवति खलु, तिङा। यतोहि लकारः अत्र कर्मार्थे कृतः वर्तते, लःकर्मणि च वहावे च क्रमकेभ्यः। अतः एतत् सर्वमपि कान्सेप्ट् अवगन्तुं, नाम अत्रत्यं विषयम् उक्तत्वम् अनुक्तत्वम् इति अवगन्तुं लःकर्मणि च वहावे च क्रमकेभ्यः इत्यस्य सूत्रस्य सामान्यतया अर्थः अस्माकं बुद्धौ भवेत्, अन्यथा अत्र स्पष्टता अग्रे न भवति। भावकर्मणोः इत्यात्मनेपदं नाम सेव्यते ते इति श्रूयते खलु, ते इति भावकर्मणोः इत्यनेन तत्र आत्मनेपदत्वं भवति इति भावः। समीचीनम्। इति अग्रे किं कथयन् अस्ति चेत् तिङन्तेन अभिहितत्वात् हरेः कर्मणो न द्वितीया इति भावः।
एवं खलु अत्र तिङन्तं यद् वर्तते तेन अभिहितत्वं वर्तते कस्य हरेः अभिहितत्वं नाम उक्तत्वम् अतः उक्ते कर्मणि एव खलु द्वितीया भवति इति उच्यते खलु उक्ते अनुक्ते कर्मणि एव द्वितीया भवति खलु उक्तं यदि कर्म तिङादिभिः तर्हि तु तत्र प्रथमा एव भवति कथयति न द्वितीया इति भावः हरिं भजति इति वाक्यार्थः नाम तत्र हरिः सेव्यते इत्यस्य वस्तुतः अर्थः कः हरिं भजति अथवा हरिं सेवते इत्येव अर्थः तस्यापि अर्थे भेदः नास्ति अर्थस्तु समानः एव कुतः तथा कथयति कर्तृकर्मलकारयोः एकरूपे एव एकरूपः एव वाक्यार्थबोधः इति वैयाकरणसमयः एवं खलु नाम कर्तृप्रयोगो वा भवतु कर्मणि वा प्रयोगः वा भवतु तत्र वाक्यार्थबोधः तु एकरूपः एव भवति वाक्यार्थबोधे तत्र भेदः न भवति नाम अर्थबोधः यः जायते तत्र अथवा यः अर्थः तस्य भवति तस्मिन् अर्थे भेदः न भवति अर्थस्तु समानः एव भवति इति भावः एवं खलु देवदत्तः ग्रामं गच्छति देवदत्तेन ग्रामः गम्यते उभयोः अपि समानः एव अर्थः इति विवक्षितम् अत्र कर्तृकर्मलकारयोः नाम कर्तृलकारः वा वर्तते कर्मणि लकारः वर्तते वाक्यार्थबोधस्तु एकरूपः एव भवति इति वैयाकरणसमयः नाम वैयाकरणानां कश्चन समयविशेषः नाम निर्धारणविशेषः इति भावः कथयति कृदिति अग्रे मूले उक्तं खलु कृत् लक्ष्म्या सेवितः इति कथयति तिङितिवत् तिङ् इतिवत् अयमपि अविभक्तिकनिर्देशः तदुदाहरणसूचनाय नाम उदाहरणानां सूचनाय एवम् अविभक्तिकपदेन निर्दिशन्ति ग्रन्थकाराः इति काचित् परिपाटी वर्तते वस्तुतः अपदन्न प्रयुञ्जीत इत्येव खलु तिङ् कृत् इति पदत्वेनैव प्रयुक्तं यद्यपि पदमपि इदं भवितुम् अर्हति तिङ् कृत् यतोहि शब्दाधिकारे अस्माभिः व्यवस्था पठिता वर्तते तिङ् इति कृत् इति पदमपि भवितुम् अर्हति परन्तु अग्रे दृष्ट्वा ज्ञायते तद्धित इति अस्ति तद्धित इति दृष्ट्वा ज्ञायते अपदं प्रयुक्तं वर्तते वा न वा अतः इमानि सर्वाणि नाम एतेषां सर्वेषाम् अपदत्वेन अविभक्तिकत्वेन निर्देशः कृतः वर्तते वस्तुतः अविभक्तिकत्वेन निर्देशे विशेषप्रयोजनं तु किमपि नास्ति वा न वा सद्यः साक्षात् प्रयोजनं तु किमपि न ज्ञायते तिङ् ततः अर्धविरामम् उक्त्वा हरिः सेव्यते इति उदाहरणं दीयतां कृत् इति नाम इति पदं मत्वा उदाहरणं दीयताम् एवमेव तद्धित इति कथनापेक्षया तद्धितः इति उच्यताम् अर्धविरामं दत्त्वा उदाहरणं दीयतां व्याख्यातृभिः स्वयम् अवगम्यते एवं खलु अतः अविभक्तिकनिर्देशत्वेन निर्देशः यः अत्र अविभक्तिकतया यः निर्देशः अत्र क्रियमाणः वर्तते तत्र स्वारस्यं किम् इति तु चिन्तनीयं भवतु कथयति लक्ष्म्या सेवितः इति अग्रे एवं खलु तत्र सेवित इति तत्र कृतप्रत्ययः वर्तते कृतप्रत्ययः तत्र व्याख्याता बोधयिष्यति ततः पूर्वं कथयन्नस्ति हरिरिति शेषः लक्ष्म्या सेवितः हरिः तर्हि अत्र कृतप्रत्ययः यः वर्तते तेन सः कृतप्रत्ययः यः कृतः वर्तते तत् पश्यन्तु भूते कर्मणि कृतः नाम भूते कर्मार्थे कृतप्रत्ययः अत्र कृतः वर्तते कर्म अत्र कः हरिः कर्म वर्तते तस्मिन् अर्थे अत्र कृतप्रत्ययः कृतः वर्तते कर्तरि तृतीया लक्ष्म्या लक्ष्मीः अत्र कर्त्री वर्तते कर्तृत्वं भजते तत्र तृतीया अग्रे वक्ष्यते केन कर्तृकरणयोस्तृतीया इत्यनेन वक्ष्यते
सम्यक्। तदेव किं कथयति, भूते कर्मणि क्तः कर्तरि तृतीया। अग्रे कथयति लक्ष्मीनिष्ठपरिचरणजनिततुष्ट्याश्रयः हरिरिति बोधः। नाम एतेन वाक्येन एतादृशः बोधः जायते। नाम लक्ष्म्यां यद्वर्तते परिचरणत्वं, नाम तस्याः यत् परिचरणत्वं वर्तते तज्जनित, नाम तत् परिचरणेन नाम सेवया जन्यते या तुष्टिः अथवा यत् तुष्टिरूपं फलं तत् फलाश्रयः हरिः भवति, फलाश्रयः च कर्म भवति इति वयं जानीमः, इति अस्माभिः सामान्येन श्रुतं पठितं। सम्यक्। आं तर्हि अग्रे तु किञ्चित् वक्ष्यते, परन्तु अत्र किं नाम अत्र कृता अभिहितः वर्तते हरिः, अथवा हरिः इति कर्म अभिहितं वर्तते। अभिहिते कर्मणि तु प्रथमा एव प्रातिपदिकार्थमात्रे प्रथमा इत्यनेन, अनभिहिते कर्मणि एव द्वितीया विभक्तिः भवति इति भावः। समीचीनं। ततः अग्रे कथयति सत्त्वप्रधानानि नामानि इति यास्कस्मृतिमनुरुध्य प्रातिपदिकेषु प्रथमान्तोपात्तविशेष्यबोधकस्य एव सर्वसम्मतत्वात्। तत्र पूर्वमुक्तं खलु, नाम लक्ष्म्या सेवितः हरिः इत्यत्र बोधः कस्य जायमानः वर्तते, हरिः, हरेः बोधः जायमानः वर्तते। अतः सत्त्वप्रधानानि नामानि, यानि नामानि वर्तन्ते तानि तु सत्त्वप्रधानानि वर्तन्ते। आख्यातं यद् वर्तते तत्तु भावप्रधानं भवति, एवं खलु। अतः सत्त्वप्रधानो नाम सत्त्वेन अत्र हरिरूपं कर्म सम्बोध्यमानं वर्तते। अतः एवं कर्मवाक्येषु कर्मप्रयोगेषु कर्मणः बोधः मुख्यतया जायते इति भावः। कथयति सत्त्वप्रधानानि नामानि इति यास्कस्मृतिमनुरुध्य, नाम यास्काचार्येणैव तथा उक्तं वर्तते। प्रातिपदिकेषु प्रथमान्तोपात्तविशेष्यकबोधस्य एव, नाम प्रातिपदिकेषु तत्र प्रथमान्तोपात्तविशेष्यबोधस्य एव सर्वसम्मतत्वात्, नाम एवं रीत्या तत्र प्रथमान्तस्य एव बोधः जायते। परन्तु यत्र तु आख्यातचर्चा भवति तत्र तु व्यापारस्य एव प्राधान्यं भवति इति पूर्वं पठितम्। एवं खलु। कथयति अत्र सेवितहरेः कर्मणः कृता अभिहितत्वान्न द्वितीया, नाम यः हरिः सेवितः तस्य अभिहितत्वं भवति, नाम उक्तत्वं भवति, अतः अत्र द्वितीया न भवति इति भावः। इतः प्राक्तनीया पङ्क्तिः वर्तते, सा पङ्क्तिः किञ्चित् सैद्धान्तिकी वर्तते। तस्य यावत् शक्यं भवन्तः अवगन्तुं यत्नं कुर्वन्तु, नापि अवगता चेदपि चिन्ता नास्ति। अत्र सेवितहरेः कर्मणः कृता अभिहितत्वान्न द्वितीया इति अयं विषयः अत्रत्यः मुख्यः वर्तते, स तु अवगन्तव्यः। नाम प्राक्तनपङ्क्तौ इदमेव, नाम एवम् अत्र क्तप्रत्ययेन यत्र अभिहितत्वं वर्तते तत्र कः बोधः जायते, बोधे जाते च कस्य प्राधान्यं भवति इति चर्चा वर्तते। अस्तु, तादृशी चर्चा च नाम तदेव उद्ग्रन्थेषु इतोपि विस्तरेण क्रियते। भवतु। ततः अग्रे भवति तद्धितेति, तद्धित इत्युक्तं। कथयति अयमपि अविभक्तिकनिर्देशस्तदुदाहरणसूचनाय, नाम उदाहरणसूचनाय अविभक्तिकनिर्देशः उच्यते इति प्रयोजनमुच्यमानं वर्तते। परन्तु सविभक्तिकनिर्देशद्वारा अपि उदाहरणं सूचयितुं शक्यते खलु, कः क्लेशः। अपदन्न प्रियुञ्जीत इति दोषः अपि अत्र उपस्थितः न भविष्यति। अस्तु, कदाचित् प्राचीनग्रन्थेषु एषा परिपाटी एतेन ग्रन्थकारेणापि दृष्टा स्यात् इति कृत्वा एषः तत्र नाम तथा रीत्या प्रयोगान् करोति, नाम उदाहरणसूचनाय अविभक्तिकनिर्देशं सर्वं करोति इति।
अग्रे कथयति शतेन क्रीतः शत्य इति मूले अस्ति खलु उदाहरणं शतेन क्रीतः शत्यः वानवः यद्यपि वयं कर्मकारकं पठन्तः स्मः तदेव कर्मादाय एव चर्चा अत्र एषु विचारेषु अपि अस्ति सम्बन्धः अस्ति कर्मणि द्वितीया विभक्ति भवति परन्तु कदा अनभिहितं यदि कर्म भवति अनभिहितत्वं च कैः सम्भवति चेत् तदेव तत्र तद्धितसमासैः अभिहितत्वम् अनभिहितत्वं च परिगणनीयं निर्णेयम् इति भावः एवं खलु ततः अग्रे कथयति शतेन क्रीतः शत्यः पटादिरिति शेषः नाम तत्र विशेषणं देयं शतेन क्रीतः शत्यः कः शत्यः पटः नाम अयं पटः तादृशः वर्तते यः शतेन क्रीतो वर्तते इति भावः एवं किल तत्र कथयति शताच्चरन्यता वशते इति यत् प्रत्ययस्तद्धितः अत्र तेन क्रीतम् इत्येतस्मिन् अर्थे शतशब्दात् यत् इति प्रत्ययः भवति शत य ततः तकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः भवति शत् य शत्य एवं खलु अतः शत्य इति जायते ततः सुप्रत्ययः तस्य अं भवति पूर्वरूपादिकं कृत्वा शत्यम् इति रूपं सिद्धं भवति एवं खलु शत्यः विशेषानुसारं लिङ्गं भवति तर्हि अत्र तदेव कथयति अग्रे अत्र कर्मणः तद्धितेन उक्तत्वात् द्वितीया कर्म वस्तुतः किम् अत्र पटः कर्म तस्य उक्तत्वं वर्तते यतोहि तस्मिन् अर्थे अत्र तेन क्रीते पटे अर्थे अत्र तद्धितप्रत्ययः उक्तः वर्तते सः तद्धितप्रत्ययः यत् अतः उक्तत्वात् प्रकृते तस्मिन् कर्मणि प्रातिपदिकार्थत्वात् प्रथमा विभक्तिः एव भवति द्वितीया तु न भवति इति भावः सम्यक् इति यद्भाष्ये परिगणनं कृतं वर्तते किं तिङ्कृत्तद्धितसमासैः इति तत्र तिङः उदाहरणं दृष्टं कृतः उदाहरणं दृष्टं तद्धितस्य च उदाहरणं दृष्टम् अधुना समास इत्येतस्य कथयति समासेति मूले उक्तं खलु समास व्याख्याता कथयति अयमपि तदुदाहरणसूचनाय एवं किल अयमपि अविभक्तिकः एव निर्देशः वर्तते तस्य उदाहरणस्य सूचनस्य कृते नाम समासेन कथम् उक्तत्वम् अथवा अनुक्तत्वं भवति इत्यपि पश्यन्तु इति भावः कथयति प्राप्तानन्द इति कथयति प्राप्तः आनन्दः यं सः प्राप्तानन्दः इति देवदत्तादिरिति शेषः नाम प्राप्तानन्दः कः देवदत्तः कः अत्र समासः बहुव्रीहिसमासो भवति बहुव्रीहिसमासे अन्यपदार्थप्रधानत्वं भवति खलु अन्यपदार्थः तत्र उक्तः भवति खलु तद् व्याख्याता कथयति गत्यर्थाकर्मक एकं सूत्रमग्रे पठिष्यते क्तप्रत्ययविधायकं गत्यर्थाकर्मकश्लिशशीं स्थास गत्यर्थाकर्मकश्लिशशीं स्थास वसजन जीर्यति वसजनरुह जीर्यतिभ्यश्च वसजनरुह गत्यर्थाकर्मकश्लिशशीं स्थास वसजनरुह जीर्यतिभ्यश्च एवं वर्तते सूत्रम् सम्यक् इत्यादिना प्राप्तेति कर्तृक्तः एवं खलु नाम प्राप्तः आनन्दः यं सः प्राप्तानन्दः अत्र प्राप्ति तत्र कर्तृक्तप्रत्ययः वर्तते इति भावः कथयति अन्यपदार्थकर्मणः बहुव्रीहिसमासेन अभिहितत्वान्न द्वितीया इति भावः अन्यपदार्थप्रधानः वर्तते बहुव्रीहिः एवं खलु तेन अभिहितः वर्तते कः देवदत्तादिः देवदत्तः अत्र कर्म वर्तते तत्र प्रत्ययः तत्प्रत्ययः स्यात् नाम एवं किल अतः तस्य बहुव्रीहिणा उक्तत्वात् बहुव्रीहिणा समासेन प्राप्तानन्द इति समासः यः वर्तते उक्तत्वात् तस्य विशेषणभूते अस्मिन् पदे अथवा विशेष्ये वा कर्मरूपे विशेष्ये वा
तथा न कथयति आनन्दकर्तृकप्राप्तिकर्मीभूत इति बोधः एवं सत्यं कर्मरूपे विशेषणे कर्मरूपे विशेष्ये अपि च विशेषणपदम् इदं समग्रमपि बहुव्रीहि समासनिष्पन्नं वर्तते तस्मिंश्च द्वितीया विभक्तिः न भवति परन्तु प्रथमैव भवति कुतः समासेन अत्र अभिधानम् उक्तत्वं वर्तते कस्य कर्मणः कर्म च कः देवदत्तः एवं खलु प्राप्तः आनन्दः यं देवदत्तम् इति भावः सः देवदत्तः प्राप्तानन्दः अतः प्रकृते कर्म तत्र प्रथमा विभक्तिरेव भवति द्वितीया न भवति तदेव कथयति प्राप्तिकर्मीभूतः इति बोधः कः देवदत्तः एवं खलु इति अभिधानं यैः भवति तत्सम्बद्धम् एकमेकम् उदाहरणमत्र प्रदत्तम् एवं खलु अभिधानं च चतुर्भिः भवति तत् परिगणनं कृतं तिङ् कृत् तद्धितसमासैः इति एवं किल परन्तु तत्र भाष्यस्य अतिक्रमणं कृत्वा एषः ग्रन्थकारः भाष्ये यैः अभिधानं भवति तत्तु तत्र स्वीकृतवान् परन्तु तत्र प्रायेण इति उक्तवान् प्रायेण नाम एतैरेव भवति इति न तत्र तिङादयः ये चत्वारः परिगणिताः इत्येतैरेव भवति इति न एतान् अतिरिच्य कश्चन अन्यः अथवा केचन वा अन्ये वा अपि भवितुमर्हन्ति यैः अभिहितत्वम् अभिधानं वा अनभिधानं वा परिगणयितुं शक्यते इति भाष्यकारस्य अतिक्रमणं विधाय केषाञ्चन कवीनां प्रयोगाणां सिद्ध्यर्थम् अतिरिक्तं यत्नं कुर्वन्नस्ति अधुना अत्र ग्रन्थकारः कः भट्टोजिदीक्षितः अतः प्रायेण इति यद् उक्तवान् अस्ति सः तस्य वचनस्य प्रयोजनमादौ अत्र पठिष्यामः ततः व्याख्याता तत्र प्रौढग्रन्थम् आदाय लघुशब्देन्दुशेखरग्रन्थस्थं विचारम् आदाय ग्रन्थकारस्य खण्डनं च अत्र करिष्यति नाम इदं सर्वं प्रायेण इति यदुक्तं भाष्यम् उल्लङ्घ्य यदुक्तं तत् प्रामादिकं तत् यदर्थं स्वीकृतं वर्तते अथवा यदर्थं यस्य प्रयोगस्य साधनाय त्वया अयं यत्नः क्रियमाणः वर्तते तस्य प्रयोगस्य सिद्धिस्तु प्रकारान्तरेणापि शक्या इति सम्यक् अतः तत्र उच्यते अग्रे अधुना आदौ ग्रन्थकारस्य मतं सः किमर्थं प्रायेण इत्युक्त्वा किं साधयन् अस्ति किं तस्य उदाहरणम् अभीष्टं वर्तते तदादौ पश्यामः यद्यपि अत्र मूले तावानेव विषयः वर्तते खण्डनविषयः तु व्याख्यात्रा उक्तः वर्तते शेखरग्रन्थस्थः तमपि पश्यामः आदौ ग्रन्थम् अवगच्छामः समीचीनं कथयति प्रायेण इत्यस्य फलं दर्शयति नाम तिङ्कृत्तद्धितसमासैः अभिधानम् इति भाष्ये यदुक्तं तत्र प्रायेण इति यद् योजितवान् तत् किमर्थं योजितवान् तस्य फलं दर्शयति किं क्वचिदिति मूले उक्तं खलु क्वचिन्निपातेनाभिधानम् इति उच्यते क्वचिन्निपातेन अपि अभिधानं भवति इति तत्र कथयति व्याख्याता विषवृक्षोपीति असाम्प्रतम् इत्यत्र अन्वेति तत्र
तत्र मूले कालिदासीयम् इदं वचनं भवति, एवं खलु। मूले पश्यन्तु, यथा नाम उदाहरणं ददाति, नाम निपातेनापि अभिधानं भवति इत्येतस्मिन् विषये तत्र उदाहरणं ददाति। कालिदासीयं वा अथवा किमपि नीतिश्लोकः कश्चन वर्तते। अस्तु, कथयति, विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इत्युच्यते। समीचीनं। तत्र विषवृक्षः अपि व्याख्याता कथयन्नस्ति, असाम्प्रतम् इत्यत्र अन्वयति। साम्प्रतम् इत्यस्य को अर्थः? अधुना, इदानीम्, एतादृशेषु अन्येपि अर्थाः भवितुमर्हन्ति, अयमपि अर्थः भवति, सम्प्रति, साम्प्रतम् इत्यादिना। तर्हि विषवृक्षोऽपि असाम्प्रतम् इत्यत्र, नाम असाम्प्रतं विषवृक्षः अपि, अथवा विषवृक्षः अपि असाम्प्रतम्। आदौ इतोपि अग्रे व्याख्यायां प्रविशेयम् अथवा प्रविशेम इत्यतः पूर्वं सामान्यतया अस्य वाक्यस्य अर्थं कथयामि। विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतं, नाम तत्र अयं विषवृक्षः यः वर्तते तस्य विषवृक्षस्य स्वयं संवर्धनं कृतं खलु। तस्य विषवृक्षस्य संवर्धनं नाम स्वयं तस्य संवर्धनं कृतम् अस्ति, तर्हि तस्य स्वयं छेदनं कर्तुम् अनुचितं वर्तते, उचितं न वर्तते। असाम्प्रतम् इत्यस्य अर्थः अनौचित्यार्थः स्वीकर्तव्यः। साम्प्रतं नाम युज्यते, असाम्प्रतं नाम न युज्यते। नाम स्वयं यदि विषवृक्षः अपि संवर्धितः वर्तते, तस्य पोषणं स्वयं कृतं वर्तते, तर्हि अपि तस्य स्वकीयेन एव हस्तेन कर्तनं, छेदनं न युज्यते, असाम्प्रतं न युज्यते इति भावः। इति सर्वं कथयेत् कदाचित् व्याख्याता अपि अग्रे। न वाक्यस्य अर्थः सामान्यतया अस्माकं बुद्धौ भवतु, ततः एव वयम् अग्रिममपि अत्र विवरणम् अवगन्तुं शक्नुमः, अन्यथा कष्टं भवति। समीचीनम्। आं, तर्हि किं कथयति, विषवृक्षोऽपि असाम्प्रतम् इत्यत्र अन्वेति। अस्तु, अन्वेति कथयति, संवर्ध्य इत्यत्र छेत्तुम् इत्यत्र च अन्वये द्वितीयापत्तेः। विषवृक्षोऽपि इति तत्र असाम्प्रतम् इत्यत्र एव तस्य सम्बन्धः वर्तते। कुतः? संवर्ध्य इत्यत्र छेत्तुम् इत्यत्र च अन्वये, नाम यदि विषवृक्षस्य अन्वयः नाम सम्बन्धः अस्मिन् वाक्ये संवर्ध्य इति ल्यबन्ते स्यात् अथवा छेत्तुम् इति तुम्नन्ते स्यात्, तर्हि तु द्वितीयापत्तिः, तर्हि तु तत्र द्वितीया विभक्तिः अपेक्षिता वर्तते। विषवृक्षः संवर्ध्य न भवति खलु, विषवृक्षं संवर्ध्य इति खलु भवति। एवमेव विषवृक्षं छेत्तुं न भवति खलु, विषवृक्षः छेत्तुम् इति न भवति खलु, विषवृक्षं छेत्तुम् इति खलु भवति। यथा अहं पाठं पठितुं गच्छामि, पाठः पठितुं गच्छामि इति न वदामः खलु, एवं खलु। अहं गृहं किं वक्तव्यम्, एवम् अहं पुल्लिङ्गस्य कश्चन शब्दः अत्र मया स्मर्तव्यः, अथवा स्त्रीलिङ्गस्य अपि वक्तुं शक्नोमि। अहं शालाम् आगत्य लिखामि इति खलु वदामः, अहं शाला आगत्य लिखामि इति न खलु वदामः। तद्वत् अत्रापि संवर्ध्य विषवृक्षम् अपि संवर्धयति, तत्र द्वितीया भवेत्। विषवृक्षमपि छेत्तुम् इति तत्र द्वितीया भवेत्। अतः विषवृक्षः इत्यस्य अन्वयः असाम्प्रतम् इत्यत्र वर्तते, न तु छेत्तं, न तु संवर्ध्य इत्यत्र, न तु छेत्तुम् इत्यत्र इति भावः। एवं खलु। अत्र सन्ति इतोपि विशेषाः,
किञ्च क्वचित् निपातेनापि अभिधानम् इत्येतस्मिन् विषये इतोपि अस्माभिः पूर्णतया ज्ञातव्यं वर्तते। निपातः कः भवति इति वयं जानीमः। अस्मिन् वाक्येपि कश्चन निपातः वर्तते, तद्विषये किञ्चित् अवधानं कुर्वन्तु। अग्रिमपाठस्य च श्रवणाय सिद्धाः भवन्तु। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्य अस्य अस्माकं क्रमे एषः पञ्चमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।